सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मार्गस्य शुद्धता। कश्चन बौद्धविहारः, तत्र शतशः शिष्याः आसन्। सर्वे साधनामार्गनिरताः। कदाचित् भगवान् बुद्धः तं विहारं द्रष्टुम् आगतवान्। विहारे सञ्चारसमये कश्चन शिष्यः महता ज्वरतापेन पीडाम् अनुभवन् तेन दृष्टः। सः झटिति तस्य सेवायाम् उद्यतः अभवत्। ललाटे जलपट्टिकादिस्थापनं कृतम्। ज्वरतापस्य न्यूनीकरणाय औषधं दत्तम्। सेवनाय द्रवाहारः दत्तः। सान्त्वनवचनानि, धैर्यपूरकवचनानि च उक्तानि। एतस्मात् सः शिष्यः नितरां सन्तृप्तः। अचिरात् एव उत्तमा निद्रा अपि तेन प्राप्ता। अनन्तरदिने ज्वरतापे न्यूनता जाता आसीत्। सः शिष्यः उपधानम् आलम्ब्य उपवेशने अपि समर्थः जातः। तेन सह सम्भाषमाणः बुद्धः अपृच्छत्, भवतः उपचाराय कोऽपि आश्रमबन्धुः न आगतः किम् इति। तदा सः शिष्यः अवदत्, ते सर्वे साधनामार्गे निरताः, सर्वदा ध्यानमग्नाः भवन्ति ते। मम उपचाराय ते कथम् आगन्तुम् अर्हेयुः इति। बुद्धः प्रतिवचनं किमपि न अवदत्। सम्यक् विश्रान्तिं स्वीकुरु इति तम् उक्त्वा सः निर्गतः। ततः प्राङ्गणे सर्वान् शिष्यान् मेलयित्वा सः अपृच्छत्, अत्रत्यः कश्चन बन्धुः ज्वरतापग्रस्तः इति किं भवद्भिः नाज्ञातम्? किमर्थं भवत्सु केनापि तस्य सेवार्थं न गतम् इति। तदा कश्चन शिष्यः अवदत्, ज्ञानप्राप्त्यर्थं ध्यानमार्गः उपदिष्टः तत्र भवता एव। केनापि कारणेन विचलितता न प्राप्तव्या इति भवता एव वयं बोधिताः। अतः तदनुगुणं व्यवहृतम् अस्माभिः इति। एतत् श्रुत्वा बुद्धः कोपेन अवदत्, मूर्खाः भवन्तः, मया यदुक्तं तत् पालयितुं भवद्भिः प्रयासः यः क्रियमाणः अस्ति सः तु स्तुत्यः एव, किन्तु मम कथनस्य आशयः तु लौकिकाकर्षणात् विचलितता नास्यात् इति। ज्ञानसाधनम् अस्माकं लक्ष्यम्। कष्टस्थितौ स्थितस्य सेवातः यः मनस्संस्कारः प्राप्येत स तु अत्युत्कृष्टः। कष्टग्रस्तानां सेवार्थं ध्यानं त्यक्तं चेदपि न कोऽपि दोषः। दीनसेवादिभ्यः एव मार्गस्य शुद्धिः। तस्याः निमित्तं प्राप्तम् अवसरम् उपेक्ष्य ध्यानमार्गेण गमनात् न किमपि प्रयोजनम्। मार्गस्य अनुसरणं यावत् मुख्यं तावदेव मुख्यं भवति मार्गस्य शुद्धता अपि। तां शुद्धताम् उपेक्ष्य भवद्भिः ध्यानमार्गस्य अनुसरणमात्रं यत् कृतं तत्तु अनुचितम् एव इति। एतस्य श्रवणात् सर्वे शिष्याः अवनतशिरस्काः जाताः।